हरिः ओं गणानां त्वा गणपतिगं हवामहे प्रियाणां त्वा प्रियपतिगं हवामहे निधीनां त्वा निधिपतिगं हवामहे वसो मम आहवजानि गर्भधमात्मजासि गर्भधम् गायत्री त्रिष्टो जगतनुष्टपङ्क्त्यास्य बृहतुष्ण्यः ककपसौचिभिषम्यन्तु त्वा द्विपदा च चतुष्पदा त्रिपदा च जगट्पदा विषन्दा च शतछन्दाः सूचिभिः शम्यन्तु त्वा सहसोमा सहछन्दस आपृतः सम्प्रमारिकयः सप्ततैव्याः पूर्वेखां पन्थामनुद्रशधीरा अन्वाले वीरेरशोन्न रश्मिनय जाग्रतो दूरमुदैति दैवं तदु सप्तशतथैवेति दूरङ्गमं ज्योतिकां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यवसौ मनीषिणो यज्ञे कृणपञ्चविदधेबुधीराः यतपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्र ज्ञानमुतचेतो धृतिशय ज्योतिरमृतं प्रजासो यस्मान्दर्थे किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत्परिगृहीतमृतेन सर्वं येन यज्ञसायते सप्तहूता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् रजः सामयजुगं यस्मिन् प्रतिशतारतना भाविवारः यस्मिन् शतकं सर्वभूतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारतिरश्वजन्मनुज्ञानेनीयते विषु गर्वाचिना इव रतसिष्ठं जतजिरं जविष्ठं तन्मे मनः शिवसङ्कल्पमस्तु हरिः ओं सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपातः सभूमिकं सर्वतस्पत्यातो तिष्ठदशाङ्कुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च भाव्यं उतामृततशेषाणो यदन्नेनातिरोहति एतावानस महिमातो ध्यायाञ्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्धौदयित्पुरुषः पादोऽस्येहा भवत्पुनः ततो विध्वंसग्रामसा शासनान् शने अभि ततो विराटजायत विराजो अधिपुरुषः स जातो अतर्षतपशात् भूमिमतो पुरः तस्मात् जगा सर्वभूतः संहृतं प्रगदाज्यं पशुसाशग्रे वायव्या नारण्या ग्राम्याशजे तस्मात् जगा सर्वभूतरिचः सामान्य जगिरे छन्दाध्वंस जगिरे तस्मात् गजायत तस्मात् दश्वा अजायन्त ये केचो भयादतः गावो हजगिरे तस्मात् जाता अया वयतं यज्ञं वरैति प्रोक्षन् पुरुगं जातमकृतः तेन देवा अयजं तदाध्यारिकयशजे यद्पुरुगं व्यदतु कथिता विकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादाौ चेते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदशद्वैश्यः वद्वाङ्गुं शूद्रो अजायत चन्द्रमा मनसो जातचक्षुः सूर्यो अजायत श्रोत्राद्वायुष प्राणश मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगं शीर्षणो द्यौः समवर्ततः पद्भ्यां भूमर्दिशः श्रोत्रा तथा लोकान् अकल्पयन्नः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाद्यं ग्रीग्मैत्मः शरदवेः सताशासन् परितयस्त्री सप्तसमितकृताः देवा यज्ञं तन्म